मित्राणि नमस्कारः। एकादशस्य अभ्यासस्य द्वितीये भागे भवतां स्वागतम्। अस्मिन् अभ्यासे वयम् अव्ययानां योगे द्वितीया विभक्तिः इति विषयं पठिष्यामः। वयं जानीमः यत् कर्तरि प्रथमा विभक्तिः भवति। सम्बोधने अपि प्रथमा विभक्तिः एव भवति इति वयं पठितवन्तः। यत्र यत्र कर्म भवति तस्मिन् कर्मणि द्वितीया विभक्तिः भवति इति वयं ज्ञातवन्तः। अधुना इतोपि केचन शब्दाः सन्ति येषां योगे द्वितीया विभक्तिः भवति। तान् शब्दान् ज्ञातुम् अधोलिखितं संवादं ध्यानेन पठन्तु। माता पुत्रीं पृच्छति, पुत्री सरणिम् उभयतः पश्य, किमपि वाहनं तु न आगच्छति। पुत्री मातुः कृते वदति, मातः सरणिम् उभयतः किमपि न आगच्छति। द्वयोः वाक्ययोः मध्ये सरणिम् उभयतः इति पदद्वयम् आगतम्। उभयतः इति अव्ययं भवति। उभयतः इति अव्ययस्य कृते एकः नियमः सर्वदा स्मरणीयः। उभयतः इति अव्ययस्य योगे सर्वदा द्वितीया विभक्तिः भवति। अतः एव सरणिम् इति अस्मिन् पदे द्वितीया विभक्तिः अस्ति। पुत्री इति कस्य शब्दस्य सम्बोधनम् अस्ति? पुत्री इति ईकारान्तस्य स्त्रीलिङ्गशब्दस्य सम्बोधनम् अस्ति। मातः इति कस्य शब्दस्य सम्बोधनम् अस्ति? उत्तमम्। मातृ इति ऋकारान्तस्य स्त्रीलिङ्गशब्दस्य सम्बोधनम् अस्ति। माता पुनः पुत्रीं वदति, पुत्री पश्य पश्य, तत्र मोटर् चालकः तीव्रगत्या आगच्छति। पुत्री मातरं वदति, मातः पश्यामि, सत्यम्, एकः मोटर् चालकः तीव्रगत्या आगच्छति। अत्र मोटर् चालकः इति कर्ता अस्ति, आगच्छति इति च क्रियापदम् अस्ति। माता वदति, तत्र एकः पुरुषः अपि मार्गं लङ्घयति। पुत्री वदति, आम् मातः, एकः पुरुषः अपि मार्गं लङ्घयति। अत्र पुरुषः इति कर्ता अस्ति। एकः इति पदं पुरुषः इति पदस्य विशेषणं भवति। मार्गम् इति कर्मपदं, लङ्घयति इति च क्रियापदं भवति। माता वदति, हा, मोटर् वाहनं पुरुषम् उपसर्पति, पुरुषस्तु पतितः, धिक् तं मोटर् चालकम्। धिक् इति शब्दस्य योगे अपि द्वितीया विभक्तिः एव भवति। अतः एव वाक्ये तम् इति द्वितीया विभक्तेः प्रयोगः कृतः। यदि तम् इति द्वितीयायां विभक्तौ भवति तर्हि प्रथमायां विभक्तौ किं रूपं भवेत्? सः इति प्रथमायां विभक्तौ भवति। अतः अत्र तत् इति दकारान्तसर्वनामशब्दः भवति। धिक् इति शब्दम् उपयुज्य अन्यानि वाक्यानि अपि वक्तुं शक्नुमः। यथा धिक् रावणं, वृथा एव सीतां पीडितवान्। धिक् पुत्रं, यः मातुः सेवां न करोति। धिक् पुरुषं, यः वृथा समयं यापयति। एतेषु वाक्येषु वयं पश्यामः यत् धिक् इति शब्दस्य योगः अस्ति। अतः रावणं, पुत्रं, पुरुषम् इति एतेषु शब्देषु द्वितीया विभक्तेः प्रयोगः अस्ति। इदानीं पुत्री मातरं पृच्छति, अम्बा, किम् आवां पुरुषम् उपसर्पा वा? माता वदति, अथ किम्, आगच्छ, पुरुषम् उपसर्पा वा। पुरुषम् उपसर्पा वा इति अंशं ध्यानेन पश्यन्तु। पुरुषम् इत्यत्र द्वितीया विभक्तिः अस्ति। अग्रे उप इति
उपसर्गः अस्ति। उप, अधि, अनु इत्यादीनाम् उपसर्गाणां योगे अपि द्वितीया विभक्तिः भवति। यथा बालकम् उपसर्पति, आसन्दम् अधितिष्ठति, मृगम् अनुधावति। पुत्री अग्रे वदति, मातः पश्य, बहवः जनाः तं पश्यन्ति। माता वदति, धिक् तान् दर्शकान्, न कोऽपि तम् उत्थापयति। अस्मिन् वाक्ये अपि पश्यामः यत् धिक् इति शब्दः अस्ति। अतः धिक् शब्दस्य योगे तान् दर्शकान् इत्यादिषु शब्देषु द्वितीयायाः विभक्तेः प्रयोगं कुर्मः। प्रथमं वाक्यं पश्यन्तु, तत्र सम्बोधनपदं किमस्ति? सम्यक्, सम्बोधनपदं मातः इति अस्ति। कर्तृपदं किमस्ति? उत्तमं, जनाः इति कर्तृपदम् अस्ति। कर्मपदम्? आम्, साधु साधु, तम् इति कर्मपदं भवति। तर्हि क्रियापदं? समीचीनं, पश्यन्ति इति क्रियापदं भवति। पुत्री वदति, मातः तस्य दण्डः अपि भग्नः। माता भिक्षुकम् उत्थापयति, वदति च, हा पथिका, कथं दण्डं विना गमिष्यसि? पथिकः वदति, मातः किं करोमि, दैवं विना न कोऽपि सहायकः। एतयोः वाक्ययोः भवन्तः पश्यन्ति यत् दण्डं विना, दैवं विना इत्यादि शब्दाः सन्ति। स्मरन्तु, विना शब्दस्य योगे अपि द्वितीया विभक्तिः भवति। अतः एव दण्डं, दैवम् इति एतयोः शब्दयोः द्वितीया विभक्तिः श्रूयते। विना इति अव्ययस्य योगे तृतीया विभक्तिः, पञ्चमी विभक्तिः चापि भवति। यथा दण्डेन विना, दण्डात् विना इत्यपि वक्तुं शक्यते। माता पुनः पथिकं वदति, पुत्र चिन्तां मा कुरु, आरोहयेतां द्विचक्रिकाम्। पुत्री, आगच्छ, एनं द्विचक्रिकाम् उपवेशयाव, अस्य गृहं प्रति च नयाव। प्रथमं वाक्यं पश्यन्तु, मा इति शब्दः आगतः अस्ति। मा इति शब्दस्य योगे अपि द्वितीया विभक्तिः भवति। अतः एव चिन्ताम् इति पदे द्वितीया विभक्तिः अस्ति। उपरि लिखितेषु वाक्येषु प्रति इति शब्दमपि पश्यन्ति खलु? प्रतिशब्दस्य योगे अपि द्वितीया विभक्तिः भवति। अतः एव गृहम् इति पदे द्वितीया विभक्तिः अस्ति। पुत्री अपि पथिकं वदति, मान्यवरा, आरोहयेतां द्विचक्रिकाम्, स्वगृहं प्रति मार्गं दर्शय। प्रथमे वाक्ये मान्यवरा इति सम्बोधनपदम् अस्ति। द्विचक्रिकाम् इति कर्मपदम् अस्ति। आरोह इति लोट्लकारस्य क्रियापदम् अस्ति। द्वितीये वाक्ये प्रति इति शब्दः अस्ति। अतः स्वगृहम् इति पदे द्वितीया विभक्तिः अस्ति। सर्वान्ते पथिकः द्वयोः प्रशंसां वदति, धन्ये, युवां यत् माम् अज्ञातम् अपि उपकुरुतः। सत्यमेव उक्तम्, अयं निजः परो वेति, गणना लघुचेतसाम्, उदारचरितानां तु वसुधैव कुटुम्बकम्। वाक्ये उपकुरुतः इत्यत्र उप इति उपसर्गः अस्ति। अतः माम् अज्ञातम् इति वाक्ययोः द्वितीया विभक्तिः अस्ति। अधोलिखितशब्दानां सम्बोधने किं रूपं भवति इति लिखन्तु। माता इति शब्दस्य सम्बोधने हे मातः इति रूपं भवति। भगिनी इत्यस्य हे भगिनी, मुनिः इत्यस्य हे मुने इति, मनुः इति शब्दस्य हे मनो, यमुना इत्यस्य हे यमुने,
गुरुः इत्यस्य हे गुरो, सौरभः इत्यस्य हे सौरभ, भ्राता इत्यस्य हे भ्रातः, नद्यः इत्यस्य हे नद्यः, पिता इत्यस्य हे पितः, बालकाः इत्यस्य हे बालकाः, बालिका इत्यस्य हे बालिके, बालिकाः इत्यस्य हे बालिकाः, शिष्यः इत्यस्य हे शिष्य, शिष्यौ इत्यस्य हे शिष्यौ, पुत्राः इत्यस्य हे पुत्राः, पुत्रः इत्यस्य हे पुत्र, शिष्ये इत्यस्य हे शिष्ये, हरिः इत्यस्य च हे हरे इति सम्बोधने रूपं भवति। उपरिलिखितेषु सम्बोधनपदेषु वयं दृष्टवन्तः यत् एकवचने एव रूपस्य परिवर्तनं जातम् अस्ति। द्विवचने बहुवचने च प्रथमाविभक्तिवत्येव सम्बोधने रूपाणि भवन्ति। यथा रामः इत्यस्य हे राम इति भवति। रामौ रामाः इति एतयोः सम्बोधने रामौ रामाः इत्येव रूपे भवतः। एवमेव स्त्रीलिङ्गे नपुंसकलिङ्गे चापि भवति। अधः पूर्वं पठितानि कानिचन अव्ययानि लिखितानि सन्ति। भवन्तः एतेषाम् अव्ययानां वाक्यप्रयोगं कुर्वन्तु। तत्र प्रथमम् अव्ययम् अस्ति प्रति इति। अस्माभिः पूर्वं पठितं यत् प्रति इति अव्ययस्य योगे द्वितीया विभक्तेः प्रयोगः करणीयः भवति। अतः किं वाक्यं भवितुमर्हति? सम्यक्, श्यामः विद्यालयं प्रति गच्छति। विद्यालयम् इत्यत्र द्वितीया विभक्तिः अस्ति। अधुना विना इति अव्ययम् उपयुज्य वाक्यस्य निर्माणं कुर्वन्तु। रामं विना दशरथः कष्टम् अनुभवति। विना इति शब्दस्य योगे अपि द्वितीया विभक्तिः भवति। अतः रामम् इत्यत्र द्वितीया विभक्तिः अस्ति। अधुना उभयतः इति अव्ययम् उपयुज्य वाक्यस्य निर्माणं कुर्वन्तु। मन्दिरम् उभयतः वृक्षाः सन्ति। उभयतः इति अव्ययस्य योगे अपि द्वितीया विभक्तिः भवति। अतः मन्दिरम् इत्यत्र द्वितीया विभक्तिः अस्ति। इदानीं परितः इति अव्ययम् उपयुज्य वाक्यस्य निर्माणं कुर्वन्तु। तडागं परितः गावः चरन्ति। परितः इति अव्ययस्य योगे अपि द्वितीया विभक्तिः भवति। अतः तडागम् इत्यत्र द्वितीया विभक्तिः अस्ति। अधुना धिक् इति अव्ययम् उपयुज्य वाक्यस्य निर्माणं कुर्वन्तु। धिक् भ्रष्टाचारिणं नेतारम्। धिक् इति शब्दस्य योगे अपि द्वितीया विभक्तिः भवति। अतः नेतारम् इत्यत्र द्वितीया विभक्तिः अस्ति। इदानीं मञ्जूषातः पदानि चित्वा रिक्तस्थानेषु पूरयन्तु। बालकाः परितः क्रीडन्ति। वयं जानीमः यत् परितः इति अव्ययम् अस्ति। तस्य योगे द्वितीया विभक्तिः भवति। अतः मञ्जूषातः द्वितीया विभक्तेः उचितं पदं स्वीकृत्य रिक्तस्थाने पूरयामः। बालकाः कं परितः क्रीडां कर्तुं शक्नुवन्ति? सम्यक्, वृक्षं परितः। अतः मञ्जूषातः वृक्षम् इति पदं स्वीकृत्य रिक्तस्थाने पूरयामः। बालकाः वृक्षं परितः क्रीडन्ति इति वाक्यं भवति। अधुना अग्रिमं वाक्यं पश्यन्तु। ते बालकाः प्रतिगन्तुं न उत्सुकाः। प्रति इति अव्ययस्य योगे अपि द्वितीया विभक्तिः भवति। मञ्जूषातः गृहम् इति पदं स्वीकृत्य रिक्तस्थाने पूरयामः। ते बालकाः गृहं प्रति गन्तुं न उत्सुकाः। अग्रिमं वाक्यम् अस्ति तत्र एकः ऐन्द्रजालिकः प्रविशति।
बालकाः उद्याने क्रीडन्ति, अतः मञ्जूषायां पदानि दृष्ट्वा वदन्तु। रिक्तस्थाने किं पदम् आगच्छेत्? सम्यक्, उद्यानम् इति पदं रिक्तस्थाने पूरयामः। तत्र एकः ऐन्द्रजालिकः उद्यानं प्रविशति इति वाक्यं भवति। तदनन्तरं सः ऐन्द्रजालिकः दृष्ट्वा तान् आह्वयति, च प्रशंसत्, कथयति आगच्छत, दर्शयामि इति। ऐन्द्रजालिकः कान् द्रष्टुं शक्नोति? मञ्जूषां दृष्ट्वा वदन्तु। सम्यक्, सः बालकान् पश्यति। तर्हि बालकान् इति पदं प्रथमे रिक्तस्थाने पूरयामः। सः ऐन्द्रजालिकः बालकान् दृष्ट्वा तान् आह्वयति इति वाक्यं भवति। इदानीं वदन्तु, सः कान् प्रशंसति? उत्तमम्, मञ्जूषायां तान् इति पदं युक्तम् अस्ति। तदैव रिक्तस्थाने पूरयामः। तान् च प्रशंसति इति वाक्यं भवति। अग्रे वाक्यम् अस्ति, कथयति आगच्छत, दर्शयामि इति। ऐन्द्रजालिकः किं दर्शयितुं शक्नोति इति मञ्जूषां दृष्ट्वा वदन्तु। साधु साधु, सः चमत्कारं दर्शयितुं शक्नोति, अतः रिक्तस्थाने चमत्कारम् इति पदं पूरयामः। कथयति आगच्छत, चमत्कारं दर्शयामि इति वाक्यं भवति। अनन्तरम् ऐन्द्रजालिकः मधुरां वंशीं वादयति, बालकाः अनुसरन्ति। वंश्याः प्रसङ्गः अस्ति, अतः मञ्जूषातः किं पदं रिक्तस्थाने पूरयामः इति ध्यानेन पश्यन्तु। सम्यक्, वंशीवादकम् इति पदं पूरयामः। बालकाः वंशीवादकम् अनुसरन्ति इति वाक्यं भवति। अत्र अनु इति उपसर्गः अस्ति, अतः वंशीवादकम् इति पदे द्वितीया विभक्तिः अस्ति। तदनन्तरं किं जातम् इति शृण्वन्तु। तस्मिन्नेव समये तत्र एकः शिक्षकः प्रविशति। सः तान् सर्वान् रक्षति च तिरस्करोति, कथयति च धिक्। ऐन्द्रजालिकः धूर्तः अस्ति। सः बालकानाम् अपहरणं कर्तुम् इच्छति, परन्तु बालकाः न जानन्ति। एषः शिक्षकः तु ऐन्द्रजालिकस्य धूर्ततां ज्ञातवान् अस्ति। सः तस्य साक्षात् तिरस्कारं करोति। अधुना मञ्जूषां दृष्ट्वा वदन्तु, किं पदं रिक्तस्थाने आगच्छेत्? उत्तमम्, ऐन्द्रजालिकम् इति पदं रिक्तस्थाने पूरयामः। तस्मिन्नेव समये तत्र एकः शिक्षकः प्रविशति। सः तान् सर्वान् रक्षति, ऐन्द्रजालिकं च तिरस्करोति इति प्रथमस्य रिक्तस्थानस्य पूर्तिः कृता। वाक्यस्य अग्रिमः भागः अस्ति, कथयति च धिक्। धिक् इति अव्ययस्य योगे द्वितीया विभक्तिः भवति इति वयं जानीमः। अतः मञ्जूषातः किम् उपयुक्तं पदं रिक्तस्थाने पूरयितुं शक्यते? साधु साधु, त्वाम् इति पदं पूरयामः। कथयति च धिक् त्वाम् इति वाक्यस्य द्वितीयः भागः भवति। अधुना समग्रं वाक्यं वदन्तु। तस्मिन्नेव समये तत्र एकः शिक्षकः प्रविशति। सः तान् सर्वान् रक्षति, ऐन्द्रजालिकं च तिरस्करोति, कथयति च धिक् त्वाम्। शिक्षकः अग्रे कथयति, किं त्वम् एतान् अपहर्तुम्? बालकानाम् अपहरणं करिष्यामि इति ऐन्द्रजालिकस्य इच्छा आसीत्। तर्हि मञ्जूषातः इच्छसि इति पदं रिक्तस्थाने पूरयामः। किं त्वम् एतान् अपहर्तुम् इच्छसि इति वाक्यं भवति। शिक्षकस्य अग्रिमं वाक्यं भवति, सङ्गीतं तु साधयति। मञ्जूषायां
पदद्वयमेव अवशिष्टम् अस्ति। जनहितम् इति अहितम् इति च। भवन्तः एव चिन्तयन्तु, सङ्गीतं जनानां हितं कर्तुं शक्नोति अथवा अहितम्? सङ्गीतं तु हितमेव करोति। अतः रिक्तस्थाने जनहितम् इति शब्दं पूरयामः। सङ्गीतं तु जनहितं साधयति इति वाक्यं भवति। घटनायाः अन्तिमं वाक्यम् अस्ति एवं मा कुरु। अवशिष्टम् एकं पदं रिक्तस्थाने पूरयामः। एवम् अहितं मा कुरु इति वाक्यं भवति। अत्र वयं पश्यामः यत् मा इति अव्ययम् अस्ति। अतः अहितम् इति पदे द्वितीया विभक्तिः अस्ति। अधुना एतस्मिन् एकादशे अभ्यासे वयं किं किं पठितवन्तः इति एकवारं स्मरामः। आरम्भे वयं पठितवन्तः कर्म नाम किं भवति। यथा कर्ता क्रियां कृत्वा यस्य वस्तुनः इच्छां करोति तत् वस्तु कर्म भवति। यथा चैत्रः इति कर्ता गमनक्रियां कृत्वा ग्रामस्य प्राप्तिं कर्तुम् इच्छति। अतः ग्रामः कर्म अस्ति। अनन्तरं वयं पठितवन्तः यत् यत्र कर्म भवति तत्र वयं द्वितीयां विभक्तिं योजयामः। अतः चैत्रः ग्रामं गच्छति इति वाक्यं भवति। अभ्यासे अग्रे वयं पठितवन्तः यत् धातोः पूर्वं यदि उप, अनु, अधि एते उपसर्गाः भवन्ति तर्हि अपि द्वितीया विभक्तेः एव प्रयोगः भवति। यथा ऐन्द्रजालिकम् अनुसरन्ति, पुरुषम् उपसर्पावा, आसन्दम् अध्यास्ते इत्यादि। तदनन्तरम् अस्माभिः अधीतम् उभयतः, परितः, प्रति, धिक् इत्यादीनाम् अव्ययानां योगे अपि द्वितीया विभक्तिः भवति। यथा ग्रामं परितः, मार्गम् उभयतः, बालकान् प्रति, धिक् दुष्टम् इत्यादि। अनन्तरं पठितं यत् क्त्वा, ल्यप्, तुमुन् इत्यादीनां प्रत्ययानां योगे अपि द्वितीया विभक्तिः भवति। यथा गुरुं दृष्ट्वा नमति, हस्तौ प्रक्षाल्य खादति, एतान् अपहर्तुम् इच्छसि इत्यादि। अभ्यासे इतोपि अस्माभिः पठितं यत् सम्बोधने केवलम् एकवचने रूपं भिन्नं भवति। अन्यत्र तु प्रथमावत्येव भवति। यथा रामः, रामौ, रामाः इति प्रथमा भवति। हे राम, हे रामौ, हे रामाः इति सम्बोधनप्रथमा भवति। एवमेव लता, लते, लताः इति प्रथमा भवति। हे लते, हे लते, हे लताः इति सम्बोधनप्रथमा भवति। एवं प्रकारेण अस्मिन् अभ्यासे वयं कर्ता, कर्म, सम्बोधनम् इति विषयत्रयं पठितवन्तः। एकादशः अभ्यासः द्वितीयः च भागः अत्र समाप्तः भवति। अग्रिमे अभ्यासे पुनः मिलामः। धन्यवादः।